येनाक्षरसम्राण्णायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्ते च वैयाकरणसिद्धान्तकौमुदी। आचार्य गौतम ध्वनिर्माणात् न श्रूयते किमपि। नैव इदानीं न। अस्तु, इदानीं तु श्रूयते न? हा, इदानीं श्रूयते। तत्र गतवर्गे वयम् अविवक्षितकर्मणः विषये चर्चा कृता। यदा अपादानादि कारकैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति वयं पठितवन्तः। अकथितं च इति सूत्रं प्रचलति। तत्र षोडशधातवः द्विकर्मकधातवः इत्युच्यन्ते। तदपि वयं गतवर्गे वयं दृष्टवन्तः। तत्र प्रत्येकं तस्य विवरणम् अस्माभिः आरब्धमासीत्। तत्र कानिचन वयं दृष्टवन्तः। दुहि दुह याच पच दण्ड ऋतिः प्रच्छि छि भ्रू शास जि मथ मुषां कर्मयुक् स्यात् अकथितं तथा स्यात् नी ऋ कृष् वः एते धातवः द्वादश धातूनाम् एकः गणः। तदनन्तरं पुनः चतुर्णां धातूनाम् अपरः गणः। एवम् आहत्य षोडश धातवः द्विकर्मकधातवः इति उच्यन्ते। तत्र गां दोग्धिपयः इति उदाहरणं दृष्टवन्तः। बलिं याचते वसुधाम् इति। तदनन्तरं तण्डुलान् ओदनं पचति, तण्डुलैः ओदनं पचति। पुनः गर्गान् शतं दण्डयति इत्यादि उदाहरणानि वयं दृष्टवन्तः। तत्र वृक्षम् अविचिनोति फलानि, माणवकं धर्मं ब्रूते शास्ति वा इत्यादि उदाहरणानि वयं दृष्टवन्तः ह्यः। तत्र यानि उदाहरणानि न दृष्टानि तानि तु इदानीं द्रष्टव्यमस्ति। तत्र एकमस्ति रुधधातोः उदाहरणमस्ति। रुधधातोः उदाहरणम् एवमस्ति। तत्र एतत् उदाहरणमस्ति। किमस्ति तत्र व्रजम् अवरुणद्धि गाम् इति अस्ति। अत्रापि व्रजम् इत्यपि कर्मपदमस्ति, गाम् इत्यपि कर्मपदमस्ति, कर्मद्वयमस्ति अस्मिन्। अवरुणद्धि अव उपसर्गपूर्वक रुधधातोः तद्रूपमस्ति रुणद्धि इति। रुधधातु रुधधातोः तत्र प्रथमपुरुष एकवचनं तत्र रुणद्धि इति अस्ति। तत्र वयं भवन्तः जानन्ति, रुधधातुं भवन्तः जानन्ति, तेन कारणेन तस्य विवरणस्य आवश्यकता नास्ति। तथापि अहं धातुम् एकवारं दर्शयामि। तत्र एतस्मिन् तत्र धातुपाठे वयं द्रष्टुं शक्नुमः, ये नवीनजनाः सन्ति तेषाम् अवगमनाय। तस्यापि ध्वनिः श्रूयते, बहु कृपया तत्
एतत् पश्यतु भवतां पुरतः इदानीं तद् धातुपाठः तस्य अस्ति। एवमस्ति रुणद्धि इति रुधधातोः रुधिर आवरणे इति धातोः रुणद्धि इति तत्र उभयपदी अस्ति। कस्मिन् गणे अस्ति भवन्तः द्रष्टुं शक्नुवन्ति। तत्र रुधादिगणे भवति। तर्हि एतदस्ति तत्र क्रियापदमस्ति। रुधधातु अपि द्विकर्मकधातुः अस्ति। रुधधातुः अपि द्विकर्मकधातुः अस्ति। तर्हि रुधधातोः प्रयोगः तत्र दर्शितः। किमस्ति? व्रजम् अवरुणद्धि गाम् इति तत्र उदाहरणम् उक्तमस्ति। तत्र वयं पश्यामः तत्र कथं तस्य अर्थ शब्दबोधः कथं भवति इति। व्रजम् अवरुणद्धि गाम् बालमनोरमां पश्यामः। बालमनोरमायाम् एतत् उदाहरणमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। व्रजम् अवरुणद्धि गाम् इति। तत्र अवरोधः नाम किमस्ति? अवरोधः नाम यत्किमपि तत्र गौ बहिर्न गच्छेत् इति कृत्वा तस्य बन्धनं, कुत्रचित् अधिकरणे स्थापनं, तस्य आशयः। अवरुणद्धि इति बन्धनं करोति इति। बन्धनं नाम किमस्ति? निर्गम प्रतिबन्धपूर्वक यत्किञ्चित् अधिकरणक चिर स्थित्यनुकूल बन्धन द्वारपिधानादि व्यापारः द्रुतेरर्थः। किञ्चित् किञ्चित् दीर्घविवरणमस्ति रुधधा। तर्हि परन्तु इण्ट्रेस्टिङ्ग् अस्ति इति कृत्वा अहं वदामि। रुधधातोः मूलार्थः कः? शब्दबोधः कः? कथं वाक्यात् शब्दार्थः? निर्गमप्रतिबन्धपूर्वक, अर्थात् तत् कदापि बहिर्न गच्छेत् इति कृत्वा यत्किञ्चित् अधिकरणक, तत्र पूर्वं यत्किमपि अधिकरणं भवति तत्र स्थिरस्थित्यनुकूल, स्थिरतया तत्रैव तिष्ठतु इति कृत्वा बन्धन द्वारपिधानादि व्यापारः रुधधातोः अर्थः। तर्हि तत्र गां निर्गमप्रतिबन्धपूर्वकं व्रजे चिरस्थितिकां करोति इत्यर्थः। तस्य वाक्यस्य कः अर्थः? गां निर्गमप्रतिबन्धपूर्वकं, एषा गौ बहिर्न गच्छेत् इति इच्छया सह, तदेव निर्गमप्रतिबन्धः। निर्गमनस्य प्रतिबन्धम् इच्छया प्रतिबन्धपूर्वकं व्रजे गोष्ठे चिरस्थितिकां करोति इत्यर्थः। चिरस्थितिकां करोति, चिरतया तत्र स्थापयति इत्यर्थः। अत्र चिरस्थितिं प्रति व्रजस्य अधिकरणत्वम् उपेक्ष्य गोद्वारा तस्थित्याश्रयतया कर्मत्वविवक्षायां द्वितीया इति। तत्र वस्तुतः गोः स्थितेः अधिकरणमस्ति व्रजः। अर्थात् व्रजे गौ तिष्ठति, व्रजे गौः स्थितिः भवति गोः। तस्मात् व्रजम् अत्र व्रजः अत्र अधिकरणमस्ति मूलतः। परन्तु अत्र अस्मिन् वाक्ये गाम् इति तु मुख्यकर्म अस्ति, प्रधानं कर्म अस्ति। तस्मात् तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण तत्र कर्मसंज्ञा भवति। तदनन्तरं तत्र कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिरपि भवति, तत्र संशयः नास्ति। व्रजमित्यत्रैव विवरणम् अस्माकं। व्रजं वस्तुतः व्रजः अत्र गोः स्थितौ किमस्ति? अधिकरणमस्ति। व्रजे तिष्ठति, व्रजे गाम् अवरुणद्धि, तत्र अधिकरणत्वम् अस्ति तस्य। परन्तु अधिकरणकारकस्य विवक्षाभावे अविवक्षितत्वे अविवक्षायां तत्र कथितं च इति सूत्रेण तत्र किं भवति? कर्मसंज्ञा भवति। कर्मसंज्ञा भवति चेत् तत् कीदृशं कर्म भवति? गौणं कर्म अथवा अप्रधानं कर्म इत्युच्यते। अप्रधानं कर्म इत्युच्यते। तर्हि तत्र अप्रधानं कर्म इत्युच्यते। तस्मात् तत्रापि कर्मणि द्वितीया इति सूत्रेणैव तत्रापि द्वितीया विभक्ति। तद् वारं वारं भवन्तः स्मरन्तु। द्वितीया विभक्तिविधायकानि सूत्राणि अनेकानि सन्ति, परन्तु द्वितीया विभक्तिविधायकं सूत्रम् एकमेव अस्ति, कर्मणि द्वितीया इति सूत्रम्। अहं प्रतिदिनम् एतत् स्मारयामि। तर्हि अत्र पश्यतु, व्रजसम्बन्धिनं गोकर्मकं चिरस्थित्यनुकूलव्यापारं करोति इत्यर्थः। तत्र कीदृशव्यापारः भवति? चिरस्थित्यनुकूलः व्यापारः। रुणद्धि इत्यस्य कः अर्थः? चिरस्थित्यनुकूलः व्यापारः। तर्हि चिरस्थित्यनुकूलव्यापारं करोति। तत्र मुख्यकर्म किमस्ति? गोकर्मकम् इति तत्र केचन प्राचीनानाम् एवं तत्र वाक्यार्थबोधः।
संबंधार्थे ते वदन्ति, व्रज संबंधार्थे तत्र द्वितीया वदति, परन्तु अस्माकं आधुनिकानां नव्यानां वैयाकरणानां पक्षे तथा नास्ति। नव्यानां वैयाकरणानां तु तत्र अधिकरणत्वम् अस्ति। एतत् प्राचीनानां सर्वत्र ते सम्बन्धमेव दर्शयन्ति, तत्र केवलं सम्बन्धस्य अविवक्षा अस्ति, तेन कारणेन तत्र द्वितीया इति प्राचीनानां मतं। तत् सर्वत्र प्राचीनानां मतम्, अस्मिन् विषये प्राचीनवैयाकरणानां मतं किञ्चित् भिन्नमस्ति, नव्यानां वैयाकरणानां मतं किञ्चित् भिन्नमस्ति इति भवन्तः सर्वदा एकवारम् अवगच्छन्तु। तर्हि एवम् उदाहरणमस्ति, व्रजम् अवरुणद्धि गाम् इति। व्रजम् अवरुणद्धि गाम् इत्यत्र कथं कथं शाब्दबोधः, तत्र अवरुणद्धि इति क्रियापदं, चिरस्थित्यनुकूलः व्यापारः, तस्य तेन व्यापारेण सम्बद्धुम् इच्छति गौ, तर्हि गौ मुख्यकर्म, प्रधानं कर्म, तस्मात् तत्र कर्तुरीप्सितमं कर्म इति कर्मसंज्ञा। तदनन्तरं पुनः कर्मणि द्वितीया इति द्वितीया। तदनन्तरं पुनः अग्रे व्रजम्, व्रजमिति अवरोधनक्रियायाः तत्र किं भवति, अधिकरणमस्ति, परन्तु तत्र अधिकरणस्य विवक्षा नास्ति, अविवक्षा अस्ति। तेन कारणेन तत्र अविवक्षायाम् अगतितं च इति सूत्रेण तत्र कर्मसंज्ञा, गौणं कर्म अथवा अप्रधानं कर्म, तस्मात् व्रजशब्दात् कर्मणि द्वितीया इति द्वितीया विभक्ति अं प्रत्ययः व्रजम् इति तत्र रूपं भवति, व्रजम् इति तत्र रूपं भवति इति तस्य विवरणमस्ति। अग्रिमम् उदाहरणमस्ति, एकैकधातोः एकैकम् उदाहरणं तत्र दत्तमस्ति। माणवगं पन्थानं पृच्छति, तत्र पन्थानं पृच्छति इति मुख्यकर्म, माणवगम् इति गौणं कर्म। एतस्य विवरणम् अहं ह्यः कृतवान् इति कृत्वा अहम् इदानीं विवरणं न करिष्यामि। तत्र पुनः अग्रिमम् उदाहरणमस्ति, वृक्षम् अविचिनोति फलानि इति अग्रिमम् उदाहरणं। वृक्षम् अवचिनोति फलानि इति अस्ति, तस्य कथं विवरणमस्ति इति पश्यतु। वृक्षात् प्रच्छाव्य फलानि आदत्ते इति, चिनोति, चिनोति इति तत्र क्रियापदमस्ति, अपचिनोति इति तत्र अस्ति, कुत्रचित् पाठे कुत्रचित् अवचिनोति इति अस्ति, अर्थात् उभयमपि समीचीनमस्ति। अवचिनोति इत्युक्ते इंग्लिश यदा प्लक्किंग इति वयं वदामः, यदा फलानि निष्कासयति यदा वृक्षात्, तदेव तत्र अपचिनोति अथवा अवचिनोति इति शब्दस्य अर्थः। तर्हि वृक्षात् तस्य आशयः कः, वृक्षात् प्रच्छाव्य प्रच्छाव्य फलानि आदत्ते इत्यर्थः, ततः एवं निष्कास्य फलानि स्वीकरोति इति तस्य आशयः। तत्र भिन्नभिन्नप्रकारेण कर्तुं शक्यते। यदा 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 वयं यदा आम्रादिकं तु बालकाः किं कुर्वन्ति, लोष्टादिकं स्वीकृत्य उपरि क्षिपन्ति, तर्हि तत् क्षेपयति, तर्हि लोष्टप्रहारादिरूपः प्रच्छाव्य आदानानुकूलव्यापारः, लोष्टप्रहारादिरूपः अपपूर्वक चिञ्जधातोरर्थः। धातु कः धातुः अस्ति, चिञ्जधातुः अस्ति, चिञ्जचयने इति तत्र चिञ्जधातुः अस्ति। भवन्तः अत्र धातुमपि अहं दर्शयामि, चिञ्जधातुः अस्ति, चिञ्जधातोः चयनार्थकधातुः अस्ति चिञ्जधातुः। तत्र पश्यतु, चिञ्जचयने इति उभयत्रापि अस्ति, चुरादिगणेपि अस्ति, अत्रापि अस्ति। पश्यतु, चिनोति इति रूपं भवति, चिनोति इति तत्र एवमस्ति, चिनोति, चिनुतः, चिन्वन्ति इति सिद्धरूपं भवति। चिनोति इत्यस्य एवम् अर्थः, चिञ्जचयने, टु कलेक्ट्, टु सिलेक्ट्, टु पिक् इत्यादि तत्र अर्थः भवति। तर्हि तस्मात् अवव उपसर्गपूर्वकं तत्र किं भवति, अवचिनोति इत्यपि पाठः अस्ति, अपचिनोति इत्यपि पाठः अस्ति, इति उभयदापि तत्र पाठः दृश्यते। तर्हि अपचिनोति इत्युक्ते वृक्षात् तत्र एवं प्रच्छाव्य फलानि स्वीकरोति इत्यर्थे तत्र प्रयोगः भवति। तर्हि एतस्य आशयः ज्ञातः। तत्र फलानि अवचिनोति, फलानि अवचिनोति इति अस्ति। फलानि अवचिनोति इत्युक्ते तत्र मुख्यकर्म किमस्ति, तत्र फलानि अस्ति, फलानि फलमस्ति मुख्यकर्म, कारणं तत्र मुख्य ईप्सिततमः किमस्ति, फलमस्ति। तस्मात् फलशब्दात् कर्तुरीप्सिततमं कर्म इति सूत्रेण तत्र कर्मसंज्ञा कर्मणि द्वितीया इति द्वितीया भवति। वृक्षः अपादानमस्ति, तस्मात् फलस्य विश्लेषः जायते।
तस्मात् विभागः जायते वृक्षात्। तस्मात् वृक्षस्य तत्र अपादानत्वम् अस्ति। प्रच्य प्रच्यौ प्रच्यौ अवधित्वात् वृक्षः अपादानं भवति। तत्र प्रच्छादौ तत्र एवं निष्कासयितुं तत्र कुतः निष्कासयति? वृक्षात् निष्कासयति फलम्, अवचिनोति। तर्हि वृक्षस्य अपादानत्वम् अस्ति, परन्तु तत्र अपादानत्वम् उपेक्ष्य कर्मत्वविवक्षायां तत्र किं भवति? कर्मत्वविवक्षा अस्ति। अकथितं च इति सूत्रेण कर्मविवक्षा कर्मत्वमस्ति। तस्मात् कर्मणि द्वितीया इति द्वितीया विभक्ति। तत्र एवं तस्य आशयः। तत्र एतद्वयम् अस्माभिः द्रष्टव्यम्। अस्मिन् वाक्ये मुख्यं कर्म किमस्ति, गौणं कर्म किमस्ति, अथवा प्रधानं कर्म किमस्ति, अप्रधानं कर्म किमस्ति इति। तत्र प्रधानं कर्म अस्ति फलानि, तत्र कर्तुरीप्सितं कर्म। अप्रधानं कर्म अथवा गौणं कर्म अस्ति तत्र वृक्षं। तस्य मूलतः अपादानत्वं, तद् अपादानत्वम् उपेक्ष्य तत्र किं कर्मत्वं भवति अकथितं च इति सूत्रेण। तर्हि तत्र एवं तत्र भवति रूपं भवति। तर्हि वयम् अत्र पश्यामः। इदानीम् अग्रे गच्छामः। तत्र प्राचीनानाम् आचार्याणां मतमपि तत्र दत्तमस्ति, तद् इदानीं वयं न पश्यामः, भवन्तः अनन्तरं पठितुं शक्नुवन्ति। माणवकं धर्मं ब्रूते शास्ति वा इति अस्ति। तत्र तत्र ब्रूञ्जवक्तायां वाचि इति ब्रू धातुः अस्ति, अनन्तरं शास् धातुः अस्ति। तर्हि द्वयमपि द्वयोः कृते एकम् उदाहरणमस्ति। तर्हि चि अनन्तरं ब्रू शास् द्वयोः कृते एकमेव उदाहरणमस्ति। तत्र द्वयम् अर्थात् किं कथं करणीयं? तस्य माणवकं पिता माणवकं धर्मं ब्रूते, अथवा गुरुः माणवकं धर्मं ब्रूते, अथवा गुरुः माणवकं तत्र एवमस्ति। तर्हि कस्यापि कोऽपि प्रश्नः आगतः अत्र मम एतत् मध्ये, अहं तस्य उत्तरं वदामि। तत् पूर्ण उदाहरणानाम् अनन्तरम् अहं तस्य तत्र एवमस्ति। माणवकः धर्मं ब्रूते इति ब्रू धातु अनन्तरं शास् धातु। तत्र पिता माणवकम् अथवा गुरुः माणवकं धर्मं ब्रूते, गुरुः माणवकं धर्मं शास्ति। एतद् उदाहरणम् अस्माभिः तत्र पूर्वम् उक्तमस्ति, पूर्वं चर्चितमस्ति। ह्यस्तनवर्गे अहं तत् कृतवान्। गुरुः बालं धर्मं ब्रूते एतत् पूर्णं डिटेल् विवरणं कृतवान्। तेन कारणेन इदानीं तस्य विवरणस्य आवश्यकता अस्ति इति अहं न पश्यामि। ब्रूते इतिवत् शास् धातुः अस्ति। शास् धातोः प्रयोगेपि एवमेव अर्थः माणवकाय धर्मं बोधयति इत्यर्थः। तत्र बोधनानुकूलव्यापारः, चोदनालक्षणो अर्थः धर्मः, तत्र इत्यादि शब्दप्रयोगात्मको भ्रूञ्जः अर्थः इति अस्ति। एवं शास् धातोः अपि एवमेवं समानार्थः, तत्र शास् धातोः अपि समानार्थः भवति इति कृत्वा तत्र एवमस्ति। प्रच्याव्य इत्यस्य कः अर्थः? प्रच्याव्य इति प्रकर्षेण चयनं कृत्वा इति, निष्कास्य तदा टु प्लक् इत्यर्थः। तत् प्लक्किङ्ग् इत्यर्थे प्रच्याव्य इति लबन्तम् अव्ययमस्ति। तत्र प्राचि धातु। अग्रे गच्छामः। तर्हि शास्ति इति तत्र तत् समानार्थे प्रयोगः अत्रापि एवमेवमस्ति। तत्र धर्मं ब्रूते इति धर्मं प्रधानकर्मं भवति, प्रधानं कर्म भवति। माणवकाय तत् करोति इति सम्प्रदानमस्ति। तेन कारणेन सम्प्रदानकारकं तत्र किं भवति? तत् सम्प्रदानकारकम् अत्र न भवति, सम्प्रदानकारकस्य विवक्षा नास्ति। तस्मात् अकथितं च इति कर्मसंज्ञा भवति इति तावत् पर्याप्तम् अस्ति। इदानीम् अग्रे गच्छामः। जि धातु, जि मथमुषाम् इति अस्ति। जि धातु, जि जये इति धातु अस्ति। जयति इति प्रयोगः। शतं जयति देवदत्तम् इति। यज्ञदत्तः देवदत्तं शतं जयति इति अस्ति। जि अभिभवे इति धातु अस्ति। जि धातु अस्ति। जि धातोः अत्र अर्थः जि धातु, जि अभिभवे इति धातोः प्रयोगः एषः। तत्र जि जये इति नास्ति, अत्र पराजयति अर्थात् एतेन सह कापि क्रीडा वा किमपि जातं यदा तस्मिन् अर्थे अयं प्रयोगः अत्र आगतः।
जि अभिभवे इति जयति भुवादि गणे अस्ति जयति इत्यस्य टू डिक्रीज टू रिड्यूस इत्यादिषु अर्थेषु परन्तु अत्र अत्र प्रयोगस्य आशयः एवमस्ति तत्र कोऽपि क्रीडा भवति अथवा किमपि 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 भवति तर्हि अथवा बलेन स्वीकरोति इत्यादि अर्थः अस्ति ग्रहणानुकूल ताडनादि व्यापारो जयतेः अर्थः तत्र एवं तत्र शाब्दबोधः अर्थात् किमपि एवं स्वीकर्तुं ताडनादिकं कृत्वापि धनं स्वीकर्तुं शक्नोति तर्हि यज्ञदत्तः देवदत्तं शतं जयति इति एक क्रियापद एक कर्तृपदं तत्र योजनीयं भवति यज्ञदत्तः देवदत्तं शतं जयति तस्य आशयः कः अस्ति तस्य आशयः एवमस्ति यदा गर्गान् शतं दण्डयति इतिवत् समानं तत्र तदेव तत्र उक्तमस्ति गर्गान् शतं दण्डयति इतिवत् व्याख्येयम् इति तस्य व्याख्या एवं करणीयम् इत्युक्ते तत्र किमस्ति तत्र शतम् इति प्रधानं कर्म शतं सुवर्णशतकं वा किमपि वा भवतु शतं तत्र तत्र मुख्यं कर्म प्रधानं कर्म तस्मात् कर्तुरीप्सितं कर्म इति कर्मसंज्ञा अनन्तरं तत्र देवदत्तः अपादानमस्ति देवदत्तात् स्वीकरोति तस्मात् तत्र देवदत्तस्य तत्र कारक अविवक्षायां तत्र कथितं च इति सूत्रेण कर्मसंज्ञा भवति तत्र कर्मणि द्वितीया इति समानमेव भवति तर्हि जी अभवत् अनन्तरं मथ धातु मथ धातोः उदाहरणमस्ति मध्नाति इति क्रियापदं भवति मथ धातु मथ इति धातु अस्ति अत्र मथ भवन्तः द्रष्टुं शक्नुवन्ति धातुं तत्र पश्यतु मथ विलोडने इति धातुः अस्ति मध्नाति एव मध्नाति इति मथति इति प्रयोगः भवति एकमस्ति अत्र तु मध्नाति इति अपरमस्ति एकक्षणं तु अपरापि धातुः अस्ति एतत् भुवादिगणस्य विलोडने अस्ति अपरमपि एकमस्ति दर्शयामि मंथ एतत् मंथति इति अस्ति एकक्षणं तत्र मन्थविलोडने इति धातोः अयं प्रयोगः तत्र मध्नाति इति तत्र सुधां विलोडने इति धातोः एव रूपमस्ति तत्र एकक्षणम् एतदेव अस्ति मंथ धातु है मंथ मुद्रणे एतदस्ति मम मुद्रणे कश्चन दोषः भवति इति मन्ये किमर्थं तद् नागच्छति अहं न जानामि मथनाति इति क्रियते चेदपि आगच्छति तदपि आगच्छति रैट् तस्मादेव रैट् अहं करिष्यामि एतदस्ति रैट् तदेव तत्र मन्थ इति बहवः धातवः भिन्नभिन्नगणेषु सन्ति इति कृत्वा तद् रूपम् आगन्तुं किञ्चित् एतदेव अस्ति रूपं भवन्तः इदानीं द्रष्टुं शक्नुवन्ति मध्नाति इति रूपं तत्र अस्ति एतदेव तत्र क्रियापदमस्ति अहं धातुं किमर्थं दर्शयामि इत्युक्ते एते धातवः द्विकर्मकधातवः इति भवता एतत् कस्मिन् गणे अस्ति इति अवगमनम् अनिवार्यमस्ति तेन कारणेन अहं प्रति धातुम् अग्रे तु एतत् सर्वं न दर्शयामि तस्य आवश्यकता नास्ति अत्र धातुविषयकः विषयः अस्ति अत्र मुख्यतः तत्र धातोः महत्त्वमस्ति 12 धातूनां तर्हि इदानीं वयं तत्र एतदस्ति पश्यतु तत्र सुधां क्षीरनिधिं मध्नाति मन्थधातु विलोडनार्थे अस्ति द्रवद्रव्यगत सारोद्भावानुकूलः
पूर्ण एतद् दृष्ट्वा भीताः मा भवन्तु। यदा वयं गृहेपि मन्थनं कुर्मः, यदा यदा दधि तत्र विलोडनं कृत्वा ततः वयं नवनीतम् इत्यादिकं कुर्मः, तत्र वयं जानीमः तक्रम् इत्यादिकं यदा तदेव कार्यं, परन्तु तद् भाषायां विवरणं करोति चेत् एतावत् दीर्घं विवरणं भवति तस्य। पश्यतु किमस्ति, द्रवद्रव्यगतसारः नाम नवनीतम् इति कुत्र भवति, द्रवद्रव्ये भवति। दधि इति द्रवद्रव्यं, तत्र यः सारः भवति सः तस्य सारस्य उद्भावनानुकूलः, अर्थात् तद् उपरि उपरि आनयनानुकूलः मन्थनदण्डभ्रमजनित संक्षोभात्मक आस्फालन किं भवति, आस्फालनपयोयो व्यापारः मन्धेरर्थः इति अस्ति। अर्थात् एवं किञ्चित् दीर्घं विवरणम् अस्ति तस्य मन्थधातोः। तत्र अर्थः भवद्भिः दृष्टं स्यात् इदानीम्। आस्फालनपर्यायो इति अस्ति, तत्र कुत्रचित् मुद्रणस्य किञ्चित् सम्यक् नास्ति। तत्र द्रवद्रव्यगत सारोद्भावनानुकूलः मन्थनदण्डभ्रमजनित संक्षोभः भवति खलु। यदि मन्थनदण्डेन विलोडनं करोति चेत् तत्र दुग्धे किं भवति, दध्नि तत्र किं भवति, संक्षोभः भवति। यदा अत्र तु क्षीरनिधि अस्ति विषयः, यदा क्षीरनिधिं मध्नाति इति अस्ति देव, तत्र एवं यदा आस्फालनपर्यायो व्यापारः मन्थेरर्थः। क्षीरोधदेः सकाशात् सुधा मन्थनदण्डभ्रमणेन सुधां मन्थनदण्डभ्रमणेन उद्भावयति इत्यर्थः। क्षीरोधति इति क्षीरसमुद्रं, तत्र देवः यदा यदा अन्ये किं कुर्वन्ति, तत्र मन्थनदण्डेन तत्र किं मध्नाति, सुधां मध्नाति इत्यर्थः। सुधां मध्नाति इत्यर्थः। तर्हि तत्र एवमस्ति, सुधा मध्नाति इत्यत्र सुधा इति प्रधानकर्म अस्ति, अमृतम् इति प्रधानकर्म तत्र अस्ति, प्रधानं कर्म तत्र अस्ति। तत्र सुधां तत्र किमस्ति, दधि इति क्षीरनिधि इति द्रवद्रव्यमस्ति, अर्थात् तद् द्रवमस्ति खलु, द्रावकमस्ति खलु, जलरूपमस्ति, द्रवद्रव्यमस्ति। द्रवद्रव्यं नाम जलप्रधानं द्रवति इति तदा तादृशवस्तु। तर्हि दधि वा भवतु, क्षीरनिधि वा भवतु, क्षीरसागरं वा भवतु, तत्सर्वं द्रवरूपत्वमस्ति, तस्य खररूपत्वं नास्ति। तर्हि तत्र तादृश तस्मात् सुधां मध्नाति। तर्हि सुधाम् इति अत्र सुधा प्रधानकर्म, अमृतं, सुधाम् इत्युक्ते अमृतम् इत्यर्थः। अमृतं तत्र प्रधानकर्म भवति। क्षीरनिधि किं भवति, तत्र क्षीरनिधिस्तु उद्भवं प्रति अपादानमस्ति, अर्थात् तस्य अपादानमस्ति। तत् क्षीरनिधेः तस्य उत्पत्तिः भवति, क्षीरनिधेः भवति। तस्मात् किं भवति, तत्र ततः उद्भावयति इति, तत् क्षीरनिधि इति अपादानमस्ति, परन्तु अपादानकारकस्य अविवक्षा अस्ति। अपादानकारकस्य अविवक्षा अस्ति इति कृत्वा तत्र किं भवति, तत्र अप्रधानं कर्म अकथितं च इति सूत्रेण इति मध् इति तस्य। देवदत्तं शतं मुष्णाति इति, मुष्णाति इति चोरयति इत्यर्थः। तत्र मुष्णाति इति अस्ति, तत्र मुष्णाति इति क्रियापदमस्ति। पश्यतु, अत्र मुषधातुः स्तेये चौर्ये, मुषधातुः स्तेये चौर्ये भवति। तत्र मुष्णाति, मुष्णीतः, मुष्णन्ति इति क्रियापदं भवति। मुषधातु क्रियादिगणः परस्मैपदी सकर्मकधातु। तत्र मुष्णाति इति तत्र वाक्यं। तत्र किमस्ति, देवदत्तं शतं मुष्णाति समानमस्ति, अधिकभेदः नास्ति। यज्ञदत्तः इति, यज्ञदत्तः देवदत्तं शतं मुष्णाति। मुषु धातोः कः अर्थः, स्तेयः, चौर्यम् इत्युक्ते तस्य विवरणम्, अपश्यति देवदत्ते तदीयं सुवर्णशतं तस्मात् अपनीय किं लिखितमस्ति, तत्र किमपि अस्ति, तत्र किमस्ति, तत्र एवमस्ति, तस्य सकाशात् तद् कथञ्चित् गत्वा चौर्यस्य पूर्णविवरणं दत्तमस्ति। तत्र तस्मात् अपनीय तत्र आदत्ते इत्यर्थः। तस्मात् अपनीय तस्मिन् विषये पश्यतु, स्तेयः नाम किं भवति इति तत्र विवरणं दत्तं। केवलं कौतुकाय पठामि अहम्,
पश्यतु परस्वामिकद्रव्यस्य स्वामिनः सकाशात् अपनीय आदानानुकूलः स्वाम्य अज्ञातः निशासञ्चार भित्तिच्छिद्रकरणादिरूप व्यापारः मुषेरर्थः। इति मुषु धातोः वाक्य शब्दार्थस्य विवरणम् एवमस्ति। किञ्चित् दीर्घं विवरणमस्ति, केवलं कौतुकम् इति कृत्वा पश्यतु। चौर्यम् इत्यत्र किं सम्भवति? परस्वामिकं द्रव्यं भवति अन्यस्य, तस्मात् स्वामिनः सकाशात् अपनीय आदानानुकूल स्वीकरणानुकूल स्वाम्यज्ञातः, स्वामी न जानीयात् यदा स्वीकारकाले स्वाम्यज्ञातः, तदर्थं किं किं करणीयं भवति? दिने तु प्रकाशे गत्वा एतत् कार्यं कर्तुं कदाचित् न शक्यते, तस्मात् निशासञ्चार, अनन्तरं निशासञ्चारं कृत्वा तत्र गच्छति, द्वारम् अलमारी सर्वम् उद्घाट्य न स्थापयति धनं चौर्यं कर्तुं, तर्हि किं करणीयं भवति? भित्तिच्छिद्रकरणादि, भित्तिकायाः छिद्रादिकं कृत्वा अन्तः गत्वा तत् किं करोति? तादृशव्यापारः मुषेरर्थः। तर्हि एवमस्ति। कोऽपि पृच्छति मुषु धातोः अर्थः कः? परस्वामिकद्रव्यस्य स्वामिनः सकाशात् अपनीय आदानानुकूलः स्वाम्यज्ञातः निशासञ्चार भित्तिच्छिद्रकरणादिरूप व्यापारः मुषेरर्थः इति। पुनः अग्रे कोऽपि धातोः अर्थं भवतां पुरतः न पृच्छेयुः। एतत् श्रुत्वा पुनः अग्रे जिज्ञासा एव न भवति। तर्हि व्यापारप्रयोज्य अपनयनपूर्वक आदानाश्रयत्वात् शतं प्रधानकर्म। अत्र अस्मिन् कर्मणि मुष्णादि इत्यत्र प्रधानं कर्म किमस्ति? तस्य ईप्सिततमं किमस्ति? शतम् इति अस्ति। शतम् इति एवं प्रयोगः। शतम् इत्युक्ते शतं सुवर्णम् इत्यादि प्रयोगः। तर्हि शतम् इति तत्र प्रधानकर्म भवति। देवदत्तात् अपनयने, देवदत्तात् अपनयति इत्युक्ते देवदत्तः तत्र अवधिः अस्ति, देवदत्तः अपादानमस्ति, देवदत्तः अपादानमस्ति, अपादानमस्ति, अपादानस्य परन्तु अत्र अविवक्षा अस्ति। अविवक्षा अस्ति इति कृत्वा तत्र अकथितं च इति सूत्रेण तत्र कर्मसंज्ञा भवति। कर्मसंज्ञा भवति कर्मणि द्वितीया इति, तत्र द्वितीया विभक्ति भवति इति। तत्र प्रधानं कर्म शतम् इति अस्ति। गौणं कर्म तत्र किमस्ति? गौणं कर्म अस्ति देवदत्तः गौणं कर्म भवति। एवं तत्र उभयत्रापि कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया विभक्ति भवति इति। तावत् एतस्य उदाहरणं। तर्हि आहत्य इदानीं 12 धातवः इदानीं तत्र अस्माभिः चर्चिताः। भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, दुह्याच्पच्दण्ड रुधि प्रचिच्छि भृ शास जि मथमुषाम् इति अस्ति। तद्विहाय चतुर्णाम् अन्येषां धातूनामपि अत्र प्रयोगः अस्ति। ह्र नि ह्र कृश वः। सामान्यतः सर्वेषां धातूनां समानार्थः यदा वयं ह्यः तस्मिन् विषयेपि ह्यः तत्र वयं पठितवन्तः। कृषीवलः, वयं तदुदाहरणं दृष्टवन्तः। कृषीवलः अजां ग्रामं नयति इति उदाहरणं वयं ह्यः दृष्टवन्तः। तदेव तत्र तस्मिन्नेव कृषीवलः अजां ग्रामं नयति, कृषीवलः अजां ग्रामं किं करोति? कर्षति, कृषीवलः अजां गां वहति इति तत्र सामान्यतः समानार्थे तस्य प्रयोगाः भवन्ति। तर्हि तस्य विवरणम् इदानीं करणीयं नास्ति। स्पष्टमस्ति, अज अत्र मुख्यकर्म अस्ति, अजां नयति इति। तत्र ग्रामः तस्य अधिकरणमस्ति, तेन कारणेन तस्य अप्रधानं कर्म इति अस्ति। तद् वयं ग्रामस्य अधिकरणत्वविवक्षायाम् अनेन कर्मत्वं तत्र उभयत्रापि कर्मणि द्वितीया इति द्वितीया। तत्र नयति वा भवतु, हरति वा भवतु, कृषधातु कर्षति, हृ धातु हरति, नि धातु नयति, कृषधातु कर्षति, वह धातु वहति इति उदाहरणानि भवन्ति तस्य। तर्हि सर्वत्र अज प्रधानं कर्म, ग्राम अविवक्षित कर्म अथवा गौणं कर्म इति भवति। तावदेतस्य विवरणमस्ति। ततः वयम् अग्रे गच्छामः। एतावत्पर्यन्तम् इदानीम् अस्माकं चर्चा जाता। शतं चेति देवदत्तं सुधां क्षीरनिधिं मथनाति, देवदत्तं शतम् उष्णाति, ग्राममचं नयति हरति कर्षति वहति वा इति तावदस्ति। अर्थनिबन्धनेयं संज्ञा इति उक्तम्। अर्थनिबन्धनेयं संज्ञा अहं ह्यः उक्तवान्। एतं विषयं मम ह्यस्तनवर्गे गतवर्गे अहं विवरणं कृतवान्। तत्
कथमस्ति अत्र शब्दनिबन्धनत्वं नास्ति इत्युक्ते एतेषामेव धातूनां प्रयोगे एवं भवति इति नियमः नास्ति अत्र एतदर्थक अन्येषां धातूनां प्रयोगे अपि एषः नियमः अस्ति केवलं शब्दनिर्देशः इति न स्वीकरणीयः अत्र इत्युक्ते तत्र ब्रूते इत्यत्र यच धातु याच याचते इत्यस्य प्रयोगे एव अकथितं कर्म भवति इति नास्ति याच धातोः अर्थे वर्तमानानाम् अन्येषां धातूनां प्रयोगे अपि अयं नियमः भवति तादृशसन्दर्भे एषा एषा कर्मसंज्ञा अर्थनिबन्धना इयं कर्मसंज्ञा अर्थात् तत्र अर्थनिबन्धनम् अस्ति अस्य अर्थनिबन्धनम् इत्युक्ते शब्दस्य विषयः नास्ति तदेव तत्र एवमस्ति तत्र पश्यतु अर्थनिबन्धनेयम् इति तस्य आशयः तत्र पश्यतु तत्र एतदर्थकधात्वन्तरसंयोगेऽपि द्विकर्मकत्वं लभ्यते इति तस्य आशयः तद् वाक्यं महत्त्वपूर्णमस्ति मनोरमायाम् एतद् महाभाष्ये कैयडादिषु एतस्य विवरणम् अस्ति तस्मात् एतदर्थकधात्वन्तरसंयोगे अपि अर्थात् अन्यधातुः परन्तु एतेषां धातूनाम् अर्थे वर्तमानाः तेषां प्रयोगे अपि किं भवति तेषां प्रयोगे अपि अयम् अकथितकर्म इति एतद् भवति तत्र एवं कुछ भाष्ये किञ्चित् अपरचर्चा अस्ति तत्र परन्तु तद् इदानीम् अस्माकं विषयः नास्ति इति कृत्वा अहं तां चर्चाम् इदानीं न करिष्यामि तत्र भाष्ये कुत्रचित् 12 धातवः 8 धातवः इत्यादि विवरणमस्ति परन्तु एतत् सामान्यतः सर्वैः अङ्गीकृतं 12 धातवः अनन्तरम् अन्ये 4 धातवः इति तस्मात् अग्रे गच्छामः तर्हि अर्थनिबन्धनस्य उदाहरणानि वदन्ति बलिं भिक्षते वसुधाम् इति एकमस्ति तदनन्तरं पुनः तत्र अपरमस्ति माणवकं धर्मं भाषते अभिदत्ते वक्ति इति तत्र ब्रूधातोः पर्यायशब्दाः अर्थात् पर्यायधातवः तस्मिन् अर्थे वर्तमानाः अन्ये धातवः भाषते अभिदत्ते वक्ति इत्यादि एतेषां धातूनां प्रयोगेऽपि अकथितं कर्म भवति माणवकः इति समानार्थकस्य उदाहरणं दत्तम् इति तत्र एकमस्ति तत्र एक दलप्रयोजनम् उक्तं कारकं किम् इति एकं दलप्रयोजनं तत्र प्रतिपादितम् अर्थात् तत्र सूत्रार्थे कीदृशमस्ति सूत्रार्थः कथमस्ति पश्यतु तत्र अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति तत्र अस्ति तत्र एवं तत्र विवरणमस्ति तर्हि तत्र तस्य आशयः तत्र एवमस्ति तत्र कारकम् इति पदं किमर्थम् इति तत्र प्रश्नः अस्मिन् सूत्रे कारकम् इति शब्दस्य किं प्रयोजनम् इति दलप्रयोजनं प्रतिपादयति तत्र आचार्यः तस्य उत्तरं वदति यत्र कारकं सीव अकथितकर्म भवति यत्र सम्बन्धार्थः भवति तत्र तु न भवति तद् दर्शयितुं कारकम् इति न भवति चेत् कारकं विहाय यत्र सम्बन्धः भवति अथवा प्रातिपदिकं भवति तत्रापि एष विषयः भवति तन् मा भवतु इति कृत्वा कारकमिति उदाहरणाय माणवकस्य पितरं पन्थानं पृच्छति इति अस्ति पितरं पन्थानं पृच्छति परन्तु कं पृच्छति पितरं पृच्छति कस्य पितरं पृच्छति माणवकस्य पितरं पृच्छति तर्हि पिता तत्र किमस्ति अप्रधानं कर्म भवति किमर्थं तत् कारकमस्ति कीदृशं कारकं तस्मात् ज्ञायते तस्मात् तस्य अधिकरणत्वम् अस्ति एकया दृष्ट्या पितुः परन्तु पित्रा सह माणवकस्य इति शब्दस्य अत्र कारकत्वं नास्ति वयं जानीमः सम्बन्धार्थे अस्ति अत्र स्वस्वामिभावादि सम्बन्धः अस्ति सम्बन्धः यत्र भवति तत्र षष्ठी विभक्ति अस्ति षष्ठी विभक्तेः सम्बन्धार्थे कारकत्वं नास्ति कारकविभक्ति नास्ति कारकं नास्ति तत् तेन कारणेन तस्मात् अत्र कारकं नास्ति इति कृत्वा अकथितं च इति सूत्रेण तत्र अप्रधानं कर्मसंज्ञा न भवति यदि सूत्रे कारकम् इति पदं नासीत् तर्हि किं भवति अपादानादिभिः अविवक्षितं कर्मसंज्ञं स्यात् इति अस्ति तर्हि माणवकस्य इत्यत्रापि
अपादानादि विवक्षा नास्ति। माणवकस्य इत्यत्र सम्बन्धविवक्षा अस्ति। माणवकस्य इत्यत्र किं नास्ति? अपादानादि विवक्षा नास्ति। तर्हि ततः अपि अकथितं च इति सूत्रेण कर्मसंज्ञा भवितुम् अर्हति स्म। परन्तु सूत्रे कारकम् इति पदस्य योजनेन माणवकस्य इति शब्दस्य तस्य कर्मसंज्ञा नास्ति, कारकत्वं नास्ति, सम्बन्धमात्रे अस्ति। तेन कारणेन तस्मात् किं न भवति? अकथितं च इति सूत्रेण कर्मसंज्ञा न भवति इति तदर्थं तदेकम् उदाहरणमस्ति। तादृश अन्येषु उदाहरणेषु अपि चिन्त्यं। तस्मात् सूत्रे कारकम् इति पदस्य प्रयोगः कृतः इति तस्य एतत् विवरणम्। एतेन सह एतस्य सूत्रस्य विवरणम् अत्र समाप्तं भवति। इदानीं वयम् एतस्मिन् विषये एकक्षणम् कर्मणि प्रयोगे द्विकर्मकाणां तु गौणे कर्मणि दुह्यादेः प्रधाने नीकृष्वहाम् इति उक्तम्। एतत् कथम् इति कश्चन प्रश्नः अत्र आगतः। तस्मिन् विषये अहं वदामि। पश्यतु, अत्र एतद् वस्तुतः अत्र पुस्तके नास्ति तस्य विवरणं, परन्तु एतत् ज्ञातव्यम्। एकः विषयः, एषः विषयः ज्ञातव्यः। केचन छात्राः मम इतः पूर्वमपि मम कारकवर्गम् आगतवन्तः, ते एतस्मिन् विषये किञ्चित् जानन्ति एव। पश्यतु, अत्र तत्र अपादानादि, अत्र मम हस्ते वस्तुतः किञ्चित् अपादानादि विशेषैः विवक्षिते वाक्यानि कथं भवेयुः, अविवक्षिते कथमस्ति इति वयं जानीमः। वयम् इदानीम् अत्र पठितवन्तः। यदा अपादानादि विशेषैः अविवक्षायां कथं भवति, कर्मसंज्ञा भवति, तानि वाक्यानि। परन्तु यदा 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 तत्र पश्यतु, एवं भवति। गोपालः गां पयः दोग्धी इति अस्ति। तर्हि तत्र तस्य एकक्षणम् एतानि वाक्यानि पश्यतु। अत्र प्रथमस्तम्भे अस्ति कर्मणः अविवक्षा, द्वितीयस्तम्भे अस्ति कर्मणः विवक्षा। रैट्? तत्र कर्मणः विवक्षा अस्ति। अत्र कथमस्ति तत्र इति पश्यन्तु भवन्तः। गोपालः गां पयः दोग्धी इति अस्ति। गोपालः गां पयः दोग्धी इति कर्मणः अविवक्षा अस्ति। तर्हि कर्मणः विवक्षायां तत्र किं भवति? तत्र एवमस्ति, गोपालः गोः पयः दोग्धी इति वाक्यं भवति। भवन्तः एतत् तत्र द्रष्टुं शक्नुवन्ति। तत्र एवम् अन्यानि वाक्यानि अपि तत्र दत्तानि सन्ति। तत्र एवमस्ति, पश्यतु। वामनः बलिं वसुधां याचते। वामनः बलेः वसुधां याचते। पाचकः तण्डुलान् ओदनं पचति। पाचकः तण्डुलानाम् ओदनं पचति इति अत्र सर्वत्र एतेषु वाक्येषु तत्र किं भवति? एकक्षणं, कस्यापि एवं सन्देशः आगतः, सम्यक् न दृश्यते इति। महोदय, अहम् इतोपि सम्यक् दर्शयितुं न शक्नोमि, कारणं मम स्क्रीन् इदानीम् आल्रेडी फुल् अस्ति। अहम् इदानीं मम लैपटॉप मध्ये इतोपि एतस्य बृहदाकारं कर्तुम् अहं न शक्नोमि। भवन्तः एवं कुर्वन्तु। तत्र यस्य कस्यापि एतत् स्माल् लेटर्स् इति पठितुं न शक्नोति भवन्तः भवताम् एक फोटो स्वीकरोतु। अनन्तरं तद् भवतां मोबैल् फोन् मध्ये तद् वृद्धिं कृत्वा तत् पश्यतु सम्यक्। अन्य उपायः इदानीं सद्य मम हस्ते नास्ति, क्षम्यताम्। पाचकः तण्डुलान् ओदनं पचति इति पाचकः तण्डुलानाम् ओदनं पचति इति भवन्तः एतद् एक स्क्रीन्शाट् स्वीकर्तुं शक्नुवन्ति।
तदनन्तरं तत्र भवन्तः तत् द्रष्टुं तदनन्तरं पुनः कृपया मह्यं वारं वारं सन्देशं कृपया न प्रेषयतु। कारणं मम ध्यानं तत्र गच्छति चेत् मम फ्लो किञ्चित् नष्टं भवति। भवन्तः यत्किमपि काचित् न्यूनता अस्ति, किञ्चित् तस्य सहनं कुर्वन्तु। तस्य परिहाराय स्वयं किञ्चित् प्रयत्नं कुर्वन्तु। भवतां हस्ते मोबैल्स् वा तादृशमस्ति भवन्तः, कारणम् अहम् अधिकम् एतत् कर्तुं प्रयत्नं करोमि चेत् मम मम वर्गस्य प्रवाहः नष्टः भवति। तेन अहं किञ्चित् यदि भवन्तः किमपि प्रष्टुम् इच्छन्ति, भवन्तः मम वर्गान्ते प्रष्टुं शक्नुवन्ति, अहम् उत्तरं वदामि। मध्ये मध्ये भवन्तः यदि मम मम तत्र एतद् आयाति, किं भवति, एतत् सन्देशः आयाति, तर्हि मम ध्यानं तत्र गच्छति। भवतां संशयः अस्ति चेत् नोट् कृत्वा भवन्तु, एतादृश कुत्रचित् भवन्तः अनन्तरं मां प्रष्टुं शक्नुवन्ति। वर्गोत्तरम् अहं वदामि, उत्तरं वदामि। चिन्ता मा कुर्वन्तु। अन्यथा किं भवति, मम पूर्णं मम ध्यानं तत्र पुनः सन्देशम् ओपन् करणीयं मया, तद् द्रष्टव्यं, पठितव्यं, तन्मध्ये मम एतत् फ्लो नष्टं भवति। क्षम्यतां, भवतां जिज्ञासाम् अहम् अवगच्छामि, परन्तु मम मम कष्टतामपि भवतः अवगच्छन्तु, तावदेव। अग्रे गच्छामः। तर्हि एतानि वाक्यानि एवं सन्ति। अनन्तरं पुनः अग्रे एतस्य मम मित्रस्य प्रश्नः आसीत्, एतद् वाक्यं किमस्ति इति। तत्र कः किं वाक्यं, गौणे कर्मणि दुह्यादेः अनन्तरं प्रधाने निहृकृष्वहाम् इति एकं वाक्यमस्ति। अर्थात् एतेषां वाक्यानाम् अकथितकर्मणः वाक्यानां तत्र कर्मणि प्रयोगे एते सर्वे इमानि द्विकर्मकवाक्यानि कर्मणि प्रयोगे कथं प्रयोक्तव्यानि। कारण तत्र कर्मणि प्रयोगः भवति चेत् कर्मणः तत्र विवक्षा क्रियापदेन भवति, कर्मवाच्यत्वं भवति। तर्हि कस्य कर्मणः, तत्र कर्मद्वयमस्ति खलु, तर्हि कस्य प्रयोगः क्रियया भवति, तर्हि इति विषयः। कारण कर्मद्वयमस्ति इति कृत्वा तस्मात् तस्य उत्तरम् एतदस्ति। किं पश्यतु भवन्तः, प्रथमद्वादशधातूनां तत्र क्रियाप्रयोगः कस्य भवति, गौणे कर्मणि भवति। गौणे कर्मणि भवति इत्युक्ते गौणकर्म इत्युक्ते किं भवति, यदा गोपालः गां पयः दोग्धि, तत्र मुख्यकर्म किमस्ति, पयः। गौणं कर्म किमस्ति, गां। तर्हि दोग्धि इत्यस्य तत्र दुह्यते इति कर्मणि प्रयोगः। तर्हि ते इति प्रत्ययः गौणकर्मणः अर्थे प्रयुक्तः वा अथवा मुख्य प्रधानकर्मणः विषये उक्तः वा इति स्पष्टमस्ति। गौणकर्मणः विषये अस्ति। प्रथमद्वादशधातूनां प्रयोगे अपि तत्र किमस्ति, तत्र स्पष्टं तत्र गौणकर्मणः तत्र कर्मणि प्रयोगः इत्युक्ते पयः इति द्वितीया एव भवति, गौः इति प्रथमा भवति कर्मणि प्रयोगे। कारणं गाम् इति तत्र गौणकर्म, गाम् इत्यर्थे तत्र तस्य गौणकर्मणः गौणकर्मणि दुह्यते इति प्रयोगः। गौणे कर्मणि द्वितीया, गौणे कर्मणि दुह्यते इति प्रयोगः। तस्मात् पुनः ततः प्रातिपदिकार्थमात्रे इति प्रथमा, गोपालेन गौः पयो दुह्यते। अन्येषां शब्दानामपि एवं वाक्यानां भवता द्रष्टव्यम्। वामनः बलिं वसुधां याचन्ते। वामनः बलिं वसुधां याचते इति अस्ति। तत्र एवमस्ति, तत्र वामनः बलिं वसुधां याचते। वसुधाम् इति मुख्यकर्म, तत्तु तदेव तिष्ठति। गौणकर्म अस्ति बलि, तस्मात् गौणे कर्मणि अत्र क्रियापदस्य प्रयोगः याच्यते इति। तर्हि बलिः इति प्रथमा, तत्र द्वितीया न भवति, पुनः बलिः। एवं पाचकः तण्डुलान् ओदनं पचति। ओदनं मुख्यकर्म, ओदनम् इत्येव भवति। तण्डुलान् इति गौणकर्म, तस्मात् तण्डुलाः पच्यन्ते इति भवति। एवं राजा गर्गान् शतं दण्डयति, राज्ञा गर्गाः शतं दण्ड्यन्ते। गोपालः तत्र गां व्रजम् अवरुणद्धि। तत्र किं भवति, गोपेन तत्र किं भवति, गां व्रजः अवरुध्यते। एवम् अन्य उदाहरणानि। एवं चैत्रः शतं चुरासुरगणः सुधां क्षीरनिधिं
मध्नाति सुरासुरगणेन सुधां क्षीरनिधिः मध्यते। अनन्तरं चैत्रः देवदत्तं शतम् उष्णाति, चैत्रेण देवदत्तः शतम् उष्यते। तत्र देवदत्तः अप्रधानकर्म। एवं तावत्पर्यन्तं 12 वाक्यानाम् एवं गौणे कर्मणि क्रियापदस्य प्रयोगः। अन्येषां चतुर्णां वाक्यानां शब्दानां धातूनां मुख्ये कर्मणि तत्र कर्मणि प्रयोगः भवति, मुख्ये कर्मणि तत्र प्रयोगः क्रियाप्रयोगः भवति। तस्मादेव तेषां चतुर्णां धातूनां पृथक् तथा स्यात् नीह् कृष्वहाम् इति आचार्यः कारिकायां पृथक् आचार्यः दत्तवान्। प्रथमं तत्र किं दत्तमस्ति, तत्र किं तत्र प्रथम 12 धातूनाम् एकगणः दुह्याच्पस्दण्डरुधि प्रचिचिभ्रु शास जिमथमुषाम् इति 12 धातूनाम् एकः गणः तत्र गौणे कर्मणि प्रयोगः भवति। कर्मणि प्रयोगे अन्येषां नी हृ कृश क्वः एतेषां चतुर्णां धातूनां मुख्ये कर्मणि प्रधानकर्मणि प्रयोगः भवति। तत्र पश्यतु, कृषिकः ग्रामम् अजां नयति। अस्मिन् वाक्ये अजाम् इति प्रधानं कर्म, ग्रामम् इति अप्रधानं कर्म। तर्हि अत्र मुख्यकर्मणि प्रयोगः भवति। नीयते, नीयते मुख्यकर्म अस्ति अजां प्रधानकर्म, तर्हि अजानीयते, अजानीयते ग्रामम् अजानीयते, ग्राममिति अप्रधानकर्म, अत्र परिवर्तनं भवति। एवमेव गोपः वृषभं गोष्ठं हरति इति, तत्र गोष्ठम् इति अप्रधानकर्म, वृषभः अत्र प्रधानं कर्म, प्रधाने कर्मणि अत्र प्रयोगः क्रियते इति। तस्मात् गोपेन वृषभः गोष्ठं ह्रियते इति प्रयोगः भवति। गोपः गोवत्सं गोष्ठं कर्षति, तत्रापि एवमेव प्रयोगः भवति। एवं एतत् कर्तृ तर्हि इदानीम् एतस्य आशयः किं भवति, तत्र तदेव मित्रेण पृष्टं, गौणे कर्मणि दुह्यातेः प्रधाने निहृकृष्वहाम् इत्यस्य कः आशयः। एतस्य आशयः एवमस्ति, दुह्यते इत्यारभ्य मुष्यते इत्यन्तं यावत् गौणे कर्मणि लकारः कृतः, अतः गौणकर्मणः अभिधानात् गौणकर्मणो न द्वितीया अपि तु प्रथमा। नियते इत्यारभ्य उह्यते इत्यन्तं यावत् किं भवति, तत्र तावत्पर्यन्तं प्रधाने कर्मणि लकारः कृतः, अतः प्रधानकर्मणः अभिधानात् प्रधानकर्मणः परा द्वितीया न अपि तु प्रथमा। अत्र दुहादयः 12 धातवः, तेषाम् एकः गणः दुह्याच्पच्दण्डरुधि क्षिप्र जिभ्रु शास जिमथमुषाम् इति एकः गणः। नीहृकृष्वः 4 धातवः, तेषाम् अपरः गणः, 4 धातवः तेषाम् अपरः गणः। दुहादीनां गौणे कर्मणि लकारः, नीहृकृष्वहां प्रधाने कर्मणि लकारः इति विवेकः इति। तत्र शास्त्रग्रन्थेषु गौणे कर्मणि दुह्यातेः प्रधाने निहृकृष्वहाम् इति वचनमस्ति भाष्यादिषु ग्रन्थेषु तत्त्वबोधिनी इत्यादिषु, तत् अत्र प्रमाणम् इति आचार्यः तत्र कथयति। तावदेव एतस्य विवरणम्। एतावत् उक्त्वा वयं पुनः अस्माकम् अग्रिमविषयं प्रति गच्छामः। एतस्मिन् विषये एतावत् विवरणं पर्याप्तम् इति अहं भावयामि। इदानीं भवतां पुरतः एकं दर्शयामि अहं। तत्र एकं चित्रं भवन्तः द्रष्टुं शक्नुवन्ति। अत्र एकं वाक्यमस्ति, छात्रः सप्ताहं वसति इति एकं वाक्यमस्ति। तत्र छात्रः सप्ताहं वसति, तत्र एकं वाक्यम्। अनन्तरं छात्रः सप्ताहं वसति, सः गोदोहं तिष्ठति इति वाक्यद्वयं तत्र अस्ति। पश्यतु, अत्र वैशिष्ट्यं नाम अत्र एकं वार्तिकमस्ति। एतस्य वार्तिकस्य उदाहरणानि एतानि। अकर्मकधातुभिर्योगे देशः, भवतां पुस्तके अस्ति, भवन्तः
वैयाकरणसिद्धान्तकौमुद्यामपि एतत् द्रष्टुं शक्नुवन्ति। पश्यतु, अग्रिमविषयः अस्ति अकर्मकधातुभिर्योगे देशः, कालः, भावः, गन्तव्यो अध्वा च कर्मसंज्ञक इति वाच्यम् इति अस्ति। एकम् उदाहरणं, तत्र एकम् एकं वार्तिकमस्ति। वार्तिकमस्ति एतत्। तस्य आशयः कः अस्ति? पश्यतु अत्र। अकर्मकः धातुभिः योगे देशः, कालः, भावः, गन्तव्यो अध्वा तत्र एवमस्ति कर्मसंज्ञक इति वाच्यं। तत्र कर्मसंज्ञाविधायकं वार्तिकमस्ति एतत्। अकर्मकधातूनां प्रयोगः यत्र भवति, भवन्तः जानन्ति। यदा अकर्मकधातवः सकर्मकधातवः इति विषये वयं पूर्वं पठितवन्तः। यत्र व्यापारस्य आश्रयः भिन्नः भवति, फलाश्रयः भिन्नः भवति, तादृशप्रयोगे सः धातुः कीदृशधातुः? सकर्मकधातुः। यस्य धातोः अर्थे फलाश्रयः व्यापाराश्रयः च समानाधिकरणं भवति, सः धातुः अकर्मकधातुः इति वयं पूर्वं पठितवन्तः। तर्हि तादृश अकर्मकधातुभिः योगे कुरु, पाञ्चालादि देशवाचकः, मास, संवत्सरादि कालवाचकः, तदनन्तरं क्रियावाचिनः, तत्र क्रियावाचिनः ये शब्दाः भवन्ति, तत्र तत् क्रियावाचिनः इति वाचकः क्रोशादि मार्गपरिमाणवाचकश्च कर्मसंज्ञां प्राप्नोति इति। अर्थात् किमस्ति? अकर्मकधातुः वाक्ये तेन धातुना सह योगे देशवाचकशब्दस्य कर्मसंज्ञा भवति। यदा उदाहरणाय कुरु, कुरुदेशः, पाञ्चालदेशः, इदानीन्तनकाले तु महाराष्ट्रदेशः, केरलदेशः इत्यादि। कुरु पाञ्चालादिदेशवाचकः। पुनः कालवाचकः। कालवाचकः इत्युक्ते तत्र किमस्ति? मास, संवत्सरादि कालवाचकः। क्रियावाचकः गोदोः इत्यादि क्रियावाचकः। पुनः गन्तव्यो अध्वा। गन्तव्यो अध्वा इत्युक्ते क्रोशादि मार्गपरिमाणवाचकश्च। मार्गपरिमाणवाचकाः तेषामपि किं भवति? कर्मसंज्ञां प्राप्नोति इति तस्य कस्य आशय अर्थः अस्ति? वार्तिकस्य अर्थः अस्ति। वार्तिकस्य एवं तस्य अर्थः भवति। अकर्मकधातुभिर्योगे इति अस्ति तत्र। तत्र वयं पश्यामः, यदि इति तस्य वार्तिकस्य अर्थः। वार्तिकस्य अर्थः अत्र उक्तः। एतदेव अत्र भवन्तः द्रष्टुं शक्नुवन्ति। तस्य एकैकस्य देशवाचकस्य कुरून् स्वपिति इति उदाहरणं, मासमास्ते इति तत्र कालवाचकस्य उदाहरणं, गोदोहमास्ते इति क्रियावाचकस्य उदाहरणं, क्रोशमास्ते इति मार्गपरिमाणवाचकस्य उदाहरणम् एवमस्ति। एतत् सर्वं तत्र अत्र दत्तमस्ति। भवन्तः तद् तत्र अकर्मकधातुभिरिति इति तत्र अस्ति। तत्र ग्रामसमूहात्मकः गुरुपाञ्चाल वन्द्यादि पर्वत्र देशशब्दः न तु ग्रामादिरपि इति। तेन ग्रामे स्वपि यदा एकैकस्य उदाहरणमपि तत्र दत्तमस्ति। तत्र किमस्ति? अकर्मकधातुः अस्ति स्वपिति इति अकर्मकधातुः अस्ति। स्वपिति इति अकर्मकधातुः। तत्र किमस्ति? स्वपिति इति अकर्मकधातोः योगे तत्र एक देशवाचकशब्दः आगतः, कुरु। कुरु इति देशः। कुरुदेशे स्वपिति इत्यर्थः। देवदत्तः कुरून् स्वपिति। देशवाचकशब्दानां सर्वदा बहुवचने प्रयोगः भवति। तत्र देवदत्तः किं भवति इति उक्तं, तत्र कुरून् स्वपिति इति तत्र वाक्यमस्ति। देवदत्तः कुरुषु निद्रां करोति इत्यर्थः। देवदत्तः तत्र कुरुषु निद्रां करोति इति अर्थः। पश्यतु अत्र कुरून् स्वपिति, देवदत्तः इति शेषः। कुरुषु, कुरुषु इत्युक्ते कुरुदेशेषु निद्रां करोति इत्यर्थः। तत्र देवदत्ता तु न द्वितीया, तत्र तिङा अपिहितत्वात् स्वपिति इति तत्र तिङ अपिहितमस्ति। तत्र कुरुशब्दात् तत्र किं भवति? तत्र स्वपिति इति अकर्मकधातु, स्वपधातु
अकर्मकधातुः अस्ति स्वपधातोः योगे तत्र देशवाचकः शब्दः कुरुशब्दः तस्मात् द्वितीया विभक्ति भवति इति तस्य आशयः। एवमेवं तत्र छात्रः कालवाचकस्य अपि उदाहरणं तत्र उक्तमस्ति। तत्र किं कालवाचकस्य उदाहरणमस्ति, छात्रः सप्ताहं वसति इति अत्र उदाहरणं। कौमुद्यां मासमास्ते इति एकम् उदाहरणं दत्तमस्ति। मासमास्ते इति, मासमास्ते इत्युक्ते मासस्य अधिकरणसंज्ञा अस्ति। तत्र मासे तिष्ठति इति अधिकरणार्थं, मासे पूर्णमासे तिष्ठति मासे भवति इत्यर्थे अस्ति। तर्हि अधिकरणसंज्ञा अस्ति कालवाचकशब्दः। तत्र मासशब्दः द्वितीया मासमस्ते। अत्र उदाहरणमस्ति छात्रः सप्ताहं वसति। उदाहरणं वसुधातु अकर्मकः, तथापि तद्योगे सप्ताहस्य कर्मत्वं भवति, ततः द्वितीया कर्मणि द्वितीया इति द्वितीया विभक्ति भवति। सप्ताह शब्दः कालवाचकः। एतस्य इतोपि कानिचन द्वित्राणि उदाहरणानि सन्ति, तेन सह वयम् अग्रिमवर्गे पुनः मिलामः। इदानीं वयम् अत्र स्थगयामः। यदि भवते कोऽपि संशयः अस्ति चेत् भवन्तः इदानीं प्रष्टुं शक्नुवन्ति माम् एतस्मिन् सन्दर्भे। अस्तु, एकं सूचनां ददामि शान्तिमन्त्रानन्तरं। कृपया भवन्तः प्रतीक्षां कुर्वन्तु। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। धन्यवादः।